नमस्ते स्नेहितरे श्रीराघवेन्द्रस्वामी अष्टोत्तरशतनामावलि ॐ स्ववाग्देवतसरिभक्विमलिकर्ते नमः ॐ श्रीराघवेन्द्राय नमः ॐ सकलप्रदात्रे नमः ॐ य नमः ॐ स्वपादभक्तपापात्रिवेदनदृष्टिवज्राय नमः ॐ हरिपादपद्मनिषेवणालब्धसर्वसम्पदे नमः ॐ देवस्वपाय नमः ॐ धैर्यशालिने नमः ॐ दुष्टग्रहनिग्रहकर्ते नमः ॐ दुस्तीर्णोपल्लवसिन्धुसेतवे नमः शेषाय नमः ॐ सन्तानप्रधायकाय नमः ॐ तापत्रय य नमः ओ पुत्रकाय नमः ॐ श्रीवैष्णवसिद्धान्तप्रतिष्ठपकाय नमः ऊ यतिकुलतिलकाय नमः ्यायुरारोग्यसुपुत्रादिवर्धनाय नमः ॐ प्रतिवादिमातङ्गकण्ठीरवाय नमः ॐ सर्वविद्याप्रवीणाय नमः रामगतासक्ताय नमः ॐ दुर्वादिभान्तरवेये नमः mantra चन्द्रिकाप्रकाशकारिणे नमः ॐ सत्यादिराजगुरवे नमः ॐ भक्तवत्सलाय नमः ॐ प्रत्यक्षफलदाय नमः ॐ ज्ञानप्रदाय नियमासन प्राणायाम रत्या ज्ञानमूर्तये नमः ॐ तपोमूर्तये नमः ॐ जपप्रख्याताय नमः ॐ दुष्टशिक्षकाय नमः ॐ शिष्टरक्षकाय नमः टीका प्रत्यक्षराता प्रकाशकाय नमः विष्णुभक्ताग्रेसराय नमः ॐ सदोपासिता अनुमते नमः ॐ पञ्चभेदप्रत्यक्षस्ता दिरोगनाशकाय नमः ॐ अग्रसम्पत्त्रदात्रे नमः ॐ ब्राह्मणप्रियाय नमः ॐ वासुदेवचलप्रतिमाय नमः ॐ कोपिदेशाय नमः ॐ बृन्दावनारूपिणी नमः ॐ वृन्दावनाथार्कताय नमः ॐ चतुरुपाश्रयाय नमः ॐ निरीश्वरमतनिवर्तक रुद्धग्रन्थकते नमः ॐ सदा स्वस्थानक्षेमचिन्तकाय नमः ॐ काषाय चेलभूषिताय नमः दण्डकमण्ड ण्डलूमण्डिताय नमः ॐ चक्ररूपहरिनिवासाय नमः ॐ लसदूध्वपुण्ड्राय नमः ॐ गात्रधृतविष्णुतरा दूरीकृतारिषड्वर्गाय नमः म्परोपदेशलब्धमन्त्रचक्रे नमः ॐ धृतसर्वधृताय नमः ॐ राजादिराजाय नमः ॐ गुरुसार्वभौमाय नमः ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಆ್ಯಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವೀಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು